अथ श्रीगोपालसहस्रनामस्तोत्रः। ओं क्लीमदेवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालप्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वशुः मत्स्यो भीमः कुः भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्ष पण्डरीकशुभावः दुर्वासा कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हरेतरुणमर्दनः सहस्राक्षापुरीभेत्ता महामारी विनाशनः शिवः शिवतमोभेता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपति श्रीनिधि श्रीमान् मापतिः प्रतिराजः वृन्दापते कुलग्रामी धामी ब्रह्म सनातनः रेवतीरमनो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामश्रियपतिः शर्वरः शर्वरी शर्व सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्तप्रमोदकः राधारतिसुखोपेतो राधामोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधालिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा सञ्जात सम्प्रीति राधा कामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चन्द्रकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली हेली हरधर प्रियः राधामुखाब्जमार्तण्डो भास्करोडविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणिप्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्तवधूमलः नागो नवाम्भो विरुदो वीरः वरदो बली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः हर्षुणामवचो ग्राही वरग्राही श्रृगालः तमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारकावास तत्पज्ञो हुताशनवरप्रदः यमुना वेगसंहारी नीलाम्बरधर प्रभुः विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो भवनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामबन्धा वैशवी भक्तानुकारी भगवान् केशवो चलधारकः येष्यः मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् गस्समृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् गन्धर्वकोटिलावण्यश्चन्द्रकोटि सुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभपुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षुभकारकः विश्वामित्रप्रियोदान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषण
भूषण संहारी साकेत पुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधूमरः माधवो मधुहा माध्वी माध्वी को माधवो मधुः मुञ्जाटवीगाहमानो धेनुकारिर्धरात्मजः वंशीवट विहारी च गोवर्धन वनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः वृणावर्त कथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्जमधुव्रतः गोपी रंजन देवज्ञो लीला कमल पूजितः क्रीडा कमलसन्दोः गोपिका प्रीतिरञ्जनः रंजको रंजनो रंगो रंगी रंगमहीरुहः आवह कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजाक्षो ब्रह्मसाक्षी योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोटीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मधुरा वल्लभोधुरी भ्रमरः कुन्दली कुन्ती श्रुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडबधोत्तामो गोपीर्क्षणतत्परः पाञ्चजन्यकरो रामी त्रिणामी वनजो जयः फाल्गुणः फाल्गुणसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः अल्पवृक्षो महावृक्षो दानवृक्षो महाबलः अङ्कुशो भूषरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो मनमाला हि भूषणः तुलसीदाम सौभाग्यो जालन्धर विनाशनः शूडः शूड्यो मृकण्डश्च भास्करो विश्वपूजितः रजस्तमोहा वह्निश्च बाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसस्सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गिलीलाङ्घलाश्रयः भारतः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायु महामखी वृषो वृषा कवि काल काली दमनकारकः कुब्जाभाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः धारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामश्यामः सुखः श्रीधः श्रीपतिः श्रीनिधिकृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधाता धाता क्रूरपरायणः रोलम्बीजः यग्रीवो वानरारिर्वनाश्रयः वनं वनाध्यक्षो महावेद्यो महामुनिः श्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बकुष्ठविनाशनः रुक्मिणी हरण प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः सहस्रेशं शिवं भद्रं भावुकं भवे
सात्विकं शुभम् शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली हिली हिली गिली गोली गोलो गोलालयो गुली भुग्गुली मारकी शाखी वटः पिप्पलकः कृति लेच्छः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोऽब्धिरकूपारः पारावारः शरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः अम्बलाश्वतरो रामो रामायणप्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भावि भयापहः पार्वती भाग्यसहितो भ्राता लक्ष्मीविलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादर्यवनो यामी यामविधायकः वंशुलीपांशुलीपांशुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिप्रभुः मनिर्दिनमनिश्चैव केदारो वदराश्रयः वदरीवनसम्प्रीतो व्यासः सत्यवतीसुतः अमरारी निहन्ता च सुधा सिन्धुर्विधूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपति श्रीधर श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परन्धाम देवदेवो महेश्वरः चक्रपाणि कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभाषो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदर कृष्णो माधवो मधुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कराक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनप्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शोणिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी भकासुरविनाशनः हेनुकासुरसङ्घात पूतनारण्यकेशरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेय प्रभु प्राज्ञो प्रतर्क्य स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो देवज्ञो देवता गुरुः क्षीराब्धीशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरधेयात्मा चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्र्यकीर्तनः कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनश्चानुरान्धनिषूदनः इन्दीवरदलश्यामो वर्ही वर्हावतंसकः मुरलीनाह्लादो दिव्यमालाबलाश्रयः सुकपोलयुगः सुभ्रूयुगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः हीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुर्निवर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रारिको
आभरणोपेत कटिसूत्र विराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्द सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियो दान्तो गोपी वस्त्रापहारकः शृङ्गारमूर्ति श्रीधाम तारको मूलकारणम् सृष्टि संरक्षणोपाय क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्तनः आदितेय प्रियो दैत्य भीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंशारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्ररङ्गनाग्निजित लक्ष्मणा समुपासितः सुधाकरकुले जातो नन्तप्रबलविक्रमः सर्वसौभाग्य सम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीसो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथ सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभाव कैवल्योदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणम् गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्षेणः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः गन्धर्वजननप्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः तमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरस्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपीज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्याहतबलेश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगहृत्पङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमणप्राण साक्षी चेतप्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो दत्तक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यशोक्षो नित्यश्रीर्नित्यमङ्गलः व्योहार्जितो जगन्नाथ श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्याम कोमलः शान्तविग्रहः गोपाङ्गनावृतो नन्दो वृन्दावनशमाश्रयः वेणुवादरतश्रेष्ठो देवानां हितकारकः बालक्रीडा समासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणिः परज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः
अपार करुणा सिंधुर भगवान भक्त तत्परः। जय जय श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम की जय जय श्री हरिवंश।